नित्यपूर्णं निराकारं निर्गुणसात्मसंस्थितं परात्परं परमेयं नित्यमानन्दकारकं हृदयाकाशमध्यस्थं शुद्धस्फटिकसन्निभम् अंगुष्ठमात्रं पुरुषं ध्यायेन्मयं हृदि तत्र स्फुरति यो भावः शृणुतं कथयाम्यहम् अगोचरं तथा गम्यं दुर्गणामादिवर्जितं निःशब्दं तु विजानीयात् स्वभावो ब्रह्म पार्वती यथा निजस्वभावेन कर्पूरं कुङ्कुमादिकं शीतोष्णं पादं समुदाहृतं रूपं च रूपातीतं च एतदाख्याहि शङ्कर श्रीशङ्करोवाच पिण्डं कुण्डलिनी सखी पादं समुदाहृतं रूपं बिन्दुनिरीयं रूपातीतं निरञ्जनं स्वयं सर्वमयो भूत्वा परं ब्रह्म विलोकयेत् परात्परतरं नान्यत् सर्वमेव निरामयं यस्यावलोकनादेव सर्वसङ्गविवर्जितः एकान्तनिःस्पृहः शान्तः तत्क्षणात् भवति लब्धं वाध्यानं लब्धं वा निःस्वामिनैव वक्तव्यं सदा सन्तुष्टमानसः सदानन्दः सदा शान्तो रमते यत्र कुत्रचित् यत्रैव तिष्ठति सोऽपि सा पुण्यकारिणः मुक्तस्य लक्षणं देवी तवाभिकथितं मया उपदेशो मया देवी गुरुमार्गेण दर्शितः अथाज्ञाता महात्मान् गुरुभक्तिस्तदात्मानं सकलं भवतीर्थितम् अनेन यद्भवेत् कार्यं तद्वदामि महातपे लोकोपकारकं देवी लौकिकं तु न भावयेत् लौकिककर्मणो यन्ति ज्ञानं वास्तवम् इदं तु भक्तिभावेन पठ्यते श्रूयते तथा लिखित्वा वा प्रतीयते सर्वकामफलप्रदं गुरुगीताविदं देवी सुखं तत्त्वमयोनितं मोहव्याधिविनाशनं स्वयमेव सदा जपेत् गुरुगीताकैकैकं मन्त्रराजमिदं ते अनेक विविधमन्त्रः परमनाहन्ति षोडशीं सर्वपापं समुद्रेकं सर्वदारिद्र्यनाशनम् अकालमृत्युहरणं सर्वसङ्कटनाशनं यक्षराक्षसभूतानां चौरव्याघ्रभयापहं महाव्याधिहरं चैव विभूतिसिद्धिदं भवेत् मोहनं सर्वभूतानां परं बन्धनमोचकं देवभूयप्रियकरं लोकानाङ्कसमानयेत् मोक्षसम्भवकरं ऋणं सद्गुणनिवर्धनं दुष्कर्मानाशनं चैव सत्कर्मसिद्धिं भवेत् भक्तितं सिद्धयेत् कार्यं प्रभातापभयापहं दुष्कर्मानाशनं चैव दुष्कर्माणां प्रदर्शकं शान्तिकरं नित्यं बन्धपुत्रफलप्रदम् आविर्भव्यकरं श्रीणं सौभाग्यदायकं परम् आयुरारोग्यं पुत्रपौत्रादिवर्धकं सर्वदुःखभयं विघ्नं नाशयेतापरान्तं सर्वबाधाप्रशमनं धर्मकाममोक्षदं यं चिन्तयते कामं तं कामनोति निश्चितं कामिनां कामधेनुश्च कल्पितस्य सुरद्रुमः चिन्तामणिं चिन्तितस्य सर्वमङ्गलकारकं जपेत्
शाक्तश्च शैवश्च गणपत्यश्च वैष्णवः शौरश्च सिद्धं देवी धर्मार्थकाममोक्षदं संसारमरणनाशार्थं भवतापनिवृत्तये गुरुगीतास्नानं तत्त्वज्ञानगुरुते सदा स एव सद्गुरुः तस्य स्थानानि सर्वाणि पवित्राणि न संशयः साधिकाहस्तु तिष्ठतिदुर्लभः तत्र देवगणाः सर्वे चित्रपीठे वसन्ति शुचिरेव सदा ज्ञानी गुरुजनाजपिनतु तस्य दर्शनमात्रेण पुनर्जन्म न विद्यते सत्यं सत्यं पुनः सत्यं निजधर्मो मयोदितः गुरुगीता समो नास्ति सत्यं सत्यं वरानने गुरुरेव गुरुधर्मो गुरुइच्छा परं तपः गुरोः परतरं नास्ति नास्ति तत्त्वं गुरुः परं धन्यमाता पिता धन्यो धन्यो वंशः कुलं तथा धन्या च वसुधा देवी गुरुभक्तिसुतर्मः शरीरमिन्द्रिया प्राणा अथ स्वजनबन्धवः पिता माता कुलं देवी गुरुरेव न संशयः अजन्मकोट्यं देवी जपव्रततपः क्रियः एतत्सर्वं समं देवी गुरुसन्तोषमात्रतः विद्याधनमलिनीव मन्त्रभक्त्यश्च ये नरः गुरुः सेवं न कुर्वन्ति सत्यं सत्यं वदाम्यहम् सर्वतीर्थाश्रयं देवी सद्गुरुशरणं भवत्यं तवाति कथितं मया शुभोऽभ्यं च प्रयत्नेन येनात्मानं प्रयस्यसि शरणानां गणेशादि देवतानां च पार्वती मनसापि वक्तव्यं मम सन्निधकारकम् अतीव चित्तशान्ते च श्रद्धाभक्तिसमन्विते प्रवक्तव्यम् इदं देवी मम त्वापि सदा प्रिये अभक्ते वञ्चके भूते प्रशान्तेन स्थिते नरे मनसापि न वक्तव्यं गुरुगीताभिनन्दे आगमो निगमश्चापि निर्वाणश्च त्रिभागमः अस्मादुद्धृत्य देवी गुरुगीतामयोदिता गुरवो बहवः सन्ति शिष्यगीतापहारकः गुरुर्वयं गुरुर्देवी शिष्यसन्तापहारकः संसारसागरसमुद्रणे कामं